ननु नामरूप व्याकरण श्रुत्यादि अनुसारेण नामरूप व्याकरण श्रुति किम अंतइमे नामरूपी व्याकरवाणी थी। नामरूप व्याकरण श्रुत्यादि अनुसारेण नीलादि शब्द शक्त्यनुसारेण च सर्वशब्दवाच्यं ब्रह्म। अत्र तु सर्वत्वं सर्वत्वं भवति सर्वनाम। ब्रह्म सर्वनाम तत् इति सर्वनाम एवं सर्वनामत्वात् सर्व इति ब्रह्मणः नाम एव भवति। सर्वत्वात् सर्वशब्दवाच्यं ब्रह्म ततः सर्वं खल्विदं ब्रह्मेति निर्देशस्य उपपद्यतां नाम न तु ब्रह्म सर्वशरीरकम्। सर्वस्य ब्रह्मात्म्ये सारवात्म्ये सति अपि शरीरत्वं शरीरशरीरित्वं न भवति। न तु ब्रह्म शरीरकम् सर्वस्य द्रव्यगुणकर्मादिरूपस्य प्रपञ्चस्य शरीरत्वात् सम्भवात्। द्रव्यैकरूपं हि शरीरम् नापि सर्वद्रव्यशरीरकं ब्रह्म इति युक्तं हस्तपादादि संस्थान विशेषरहितानां काष्ठलोष्ठादीनां शरीरत्वात् सम्भवात्। न तर्हि एव तत्र तैत्तिरीयश्रुतिः तिक्तिर इत्यादि पक्षिणां रूपकं विषेण तत्र शरीरत्वं तस्य आत्मा तस्य अंतर आत्मा शरीरं विज्ञान शरीरम् आनंद शरीरम् एवं तत्र शरीरत्वम् अपि तत्र कर हस्तपादादि तत्र शिराः बाहु पुच्छादि अवयव रूपेणैव शरीरत्वं साधितम्। अत्र शंका क्रियते मनुष्य पक्षी शरीर सरीसृप तरु गुल्मलतादि सकल शरीरासाधारणस्य एकस्यानुगतस्य संधानवन्त एव संधान एव ब्रह्मोपासीत शांत एव संधान शेष भावात् संस्थान विशेषकृतं न शरीर लक्षणम्। तत्र संस्थान विशेषकृतं शरीर लक्षणं न भवति किन्तु यस्य चेतनस्य यद्द्रव्यं सर्वात्मना धार्यं नियम्यं शेषभूतं वा तत्तस्य शरीरम् इति लक्षणम्। तत्र शरीर शरीरी शरीरत्वं किं शरीरलक्षणं यस्य चेतनस्य यद्द्रव्यं सर्वात्मना धार्यं नियम्यं शेषभूतं तद्भवति तस्य शरीरम्। अतः प्रपञ्चस्य ब्रह्मशरीरत्वम् उक्तलक्षणयोगादियुक्तम् इति चेत् मय्यम् ये वादी तत्र प्रत्यवस्थितः चिदचिद प्रपंचलक्षण शरीरः शरीरत्वं ब्रह्मणः न उपपन्नम् इत्यत्र वादिना प्रत्याक्षिप्तं यत् तन्न अतः प्रपंचस्य ब्रह्मशरीरत्वम् उक्तलक्षणयोगात् युक्तम् इति चेत् उक्तलक्षणयोगात् संस्थान विशेषकृतं शरीरत्वम् इति चेत् तन्न सर्वात्मना इत्यस्य धार्यत्वादीनां तदेक प्रतिसंबंधित्वम् अर्थ इति अन्य योग व्यवच्छेद परत्वांगीकारे परमेश्वरस्यापि धार्य नियम्य शेषभूत अस्मदादि शरीरेषु अव्याप्तेः। तो अत्र शरीरेषु अपि नानात्व प्रसंगः स्यात्। प्रपंचस्य ब्रह्मशरीरत्वं यदि स्वीक्रियते तो परमेश्वरस्यापि धार्य नियम्य अशेषभूतः यस्य शरीरं तत्तस्य नियम्यम् अपि भवति नियामकत्वम् अपि भवति तस्य शरीरस्य नियामकत्वम् अपि भवति धारकत्वम् अपि भवति। तो सशेषभूत सर्वास्मादि शरीरेषु अपि तत्र व्याप्तेः यावदवस्थानं तद्धार्यत्वादि नियमः तदर्थ इति अयोग व्यवच्छेद परत्वांगीकारेपि तत्र अयोग व्यवच्छेद परत्वांगीकारः अयोग व्यवच्छेद परत्वं यदि अंगीक्रियते तर्हि अपि तेषु अव्याप्तेः। तत्र स्वप्नादौ अस्य अतिव्याप्तिः स्वप्नसमये शरीरात् निष्क्रान्तस्य मूर्छादशायाम् अत्यन्त अक्षवस्य च जीवस्य शयाने शरीरे तद्धार्यत्व नियम्यत्व
तत्शेषत्वाभावात्। तो तदानीमपि तो तद्वत् परमेश्वरस्य शरीरत्वम् अत्र किं बाधा का कहा जाता यत् नानात्व अस्मदादिषु अस्मदादीनाम् इव परमेश्वरस्य नानाशरीरित्वम् अपि तत्र प्रसक्ष्यते। तो तत्र शरीरस्य व्यष्टिशरीराणां स्वप्नावस्थायां मूर्छादिदशायां स्वप्नमूर्छादौ तत्र धार्यत्व नियमः न भवति। तत्र शरीरं किं भवति मूर्छिता विसंज्ञः निपतति। तो तत्र मूर्छायाम् अत्यन्त अक्षमस्य च जीवस्य शयाने शरीरे धार्यत्व नियमत्व शेषत्वं तत्र न सिद्ध्यति। एवं व्यष्टिशरीरे तो एकस्मिन्नेव कस्मिंश्चित् परिच्छिन्ने शरीरे यदि धार्यत्वं नियम्यत्वं न भवति तो तद्वदन्यत्रापि अन्यत्र स्थलेषु अपि न भविष्यति। एवं कृत्वा परमेश्वरस्य चिदशरीरित्वं ब्रह्मणः न सुसंगतम् इति पूर्वपक्षः। धार्यत्वादि योग्यता विवक्षायां चैत्रशरीरस्य मैत्रादीन् प्रति शरीरत्वापत्तेः। तो तत्रापि अन्येष्वपि उपलक्ष्यते। कारिकायामपि एवं विधः कश्चित् ये वर्तते नियमः तत्र प्रतिपादितम्। ये स्वप्नसमये मूर्छादिदशायां तत्रतिव्याप्तिः और धार्यत्वा एतावता धार्यत्वं निवारितम्। धार्यत्व नियम्यत्व तत् शेषत्व न भवति। अत एव शरीरित्वम् एव तत्र नास्ति। चैत्रमैत्रादीनां जीवस्य शरीरित्वं नास्ति और समष्टि ब्रह्मणः समष्टि शरीरत्वे तु विषये तु तत्तु नैव सुसंगतम्। धार्यत्वादि योग्यता विवक्षायां चैत्रशरीरस्य मैत्रादीन् प्रति शरीरत्वापत्तेः। यदि धार्यत्वादि योग्यता यदि धार्यत्वं शरीरित्वे योग्यता धार्यत्वम् एव शरीरित्वं स्यात् चेत् तो चैत्रशरीरस्य मैत्रादीन् प्रति अपि शरीरत्वापत्तेः। तो चैत्रं मैत्रस्य शरीरं मैत्रः चैत्रस्य शरीरं क्वचित् अन्योन्य धारकत्व धार्यत्व धारकत्व धार्यत्वम् अपि प्रसिद्धम् उपलभ्यते। परशरीरानुप्रवेशादिधारणात् धारणा हेत्वादि असमवधानात् परं तद्धारणादि अभावः। तो परशरीरानुप्रवेशे अपि धारणा भवति। एवं चैत्रस्य मैत्रादिशरीरत्वं तत्र अभिन्नम् इति उच्यते। मैत्र्याभिन्नेन चक्षुषा सर्वेषामपि हि सर्वं शरीरं सर्वदा धार्यत्वादि योग्यम् एव। परशरीरानुप्रवेशादि धारणा तत्र प्रविश ये उत्क्राम भवन्ति योगिनः परकायप्रवेशादौ प्रवेशं जानन्ति योगिनः ते विसंज्ञे मूर्छिते अन्यशरीरान् प्रविश्य तान् धारयन्ति। यथा तेषा कस्यचित् राज्ञः सुधन्वा राज्ञः प्रसङ्गे आद्यशङ्कराचार्यः तस्य शरीरे प्रविश्य स तु जीवति। एवमेव परकायानुप्रवेशादि साधारण हेत्वाद्य समवधानात् परं तद्धारणात् अभावः। तत्र तु केवलम् अपवादवे एव। यावत् परकाय प्रवेशः यावत् परकायं प्रविष्टः तावदेव तस्य धारणा भवति। सदैव धारणा तु नैव भवति। तत एव पिशाचः परशरीरम् अनुप्रविष्टः तद्धारयति स्वाभिमतकार्येषु नियच्छति तत्प्रयुक्तसुखभोगेन तत्शेषी च भवति। तो तर्हि एव धारण तस्य नाम धारणा तद्धारणत्वं तत्र धारकत्वं तत्र महत्कष्टेन भवति। यथा पिशाचग्रस्तः कश्चित् जनः परशरीरे अनुप्रविष्टः तं धारयति स्वाभिमतपिशाचः तत्र करस्फोटन और किं भवति शिरस्ताडनादिकम् और उच्चैः चीत्कारादिकं यत्किमपि जनानां शरीरे प्रविश्य कारयति तत्तेन वराकेन क्रियते।
तत् प्रयुक्त सुखभोगेन तत्शेषी च भवति। तो तत्प्रयुक्त सुखभोगेन तस्य अर्थात यम प्रविशति तस्य तत्शेषी सुखभोगेन तत्शेषी च भवति, किन्तु तद्धारणं न भवति। तस्य नाम भवति पिशाचेन ग्रस्तः। पिशाचः ग्रसति, न तु धारयति। तत्र धारणा धार्यत्व और नियमत्व, तत्र नियमत्वे सति नियमत्वे पिशाचः सकृद्ग्रही ग्रस्तः पिशाचग्रस्तः पिशाचेन यथा कार्यते तथैव करोति साधु, किन्तु तस्य नाम धारणा न भवति। तो भूतिग्रहणदानादिभिश्च परे शरीरस्य धारयितारो नियन्तारशेषिणश्च भवन्ति। तो तद् नियन्तारः शेषिणश्च परशरीरस्य धारयितारः नियन्ता शेषण भूतिग्रहण दानादिभिः। भूतिग्रहण ये भृति वर्तते भूतिव भृतिग्रहणं ये प्रातिस्विकम्। प्रातिस्विकदानेन यदा कस्मिंश्चित् वेतनं दत्त्वा तस्मात् यत्किमपि कारयितुं शक्यते। तो एवं भूतिग्रहणदानादिभिश्च परे परशरीरस्य अन्यः तस्य शरीरस्य धारयितारो नियन्तारश्च शेषिणश्च भवन्ति। संस्कारद्रव्यसंयोजनपूर्वकं हस्तेन धृत्वाग्नौ प्रतापनेन निष्पादितेषु तत्कालमेव भक्षितेषु भक्ष्यविशेषेषु अतिव्याप्तेश्च। अत्र वादिना अत्र ये उदाहरणं दीयते तस्य उपोद्बलकत्वेन यद् ब्रह्मशरीरत्वम् अनुपपन्नं ब्रह्मणः यदचित् प्रपञ्चशरीरत्वम् अनुपपन्नं तस्य खण्डनाय अत्र युक्तयः दीयन्ते, उदाहरणानि प्रस्तूयन्ते। एकस्तु प्रेतस्य, द्वितीयः भृतकेभ्यः यस्मै वेतनं दीयते, वेतनं दत्त्वा तस्मात् यत्किमपि कारयितुं शक्यते। परशरीरस्य धारयितारो यन्तारश्च शेषणश्च भवन्ति। संस्कार द्रव्य संयोजन पूर्वकं हस्तेन धृत्वाग्नौ प्रतापनेन निष्पादितेषु तत्कालमेव भक्षितेषु भक्ष्यविशेषेषु अतिव्याप्तेश्च। किन्तु अत्र नियन्तारः शेषिणः नियन्ता धारयितारः भवन्ति, नियन्तारश्च भवन्ति भृतिग्रहणादिभिः। किन्तु संस्कारद्रव्यसंयोजनपूर्वकं हस्तेन धृत्वा अग्नौ प्रतापनेन हस्तेन धृत्वा अग्नौ यत् संयोजन विधौ हस्तेन धारयित्वा वह्नौ प्रताप्यते, यत् शुष्कवादीनां प्रतापनं भवति। तत्र निष्पादितेषु तत्कालम् एव भक्षितेषु भक्ष्यविशेषेषु अतिव्याप्तेषु। तत्र भक्ष्यविशेषे अस्य अतिव्याप्तिर्भवति। तस्य भक्ष्यविशेषे तस्य धारयितारः हस्तेन धृतम् और नियन्तारः तत्कालम् एव भक्षितविषये तत्र अतिव्याप्तिः। नैतानि लक्षणानि शरीरस्य तेनैव अग्नौ यत् प्रतापितं हस्ते च धृतम् और यत् तत्कालम् एव भक्ष्यविशेषे भक्तिविशेषत्वे सति अपि तस्य शरीरित्वं न भवति। नैतानि लक्षणानि शरीरस्य यनेनैव अस्य ब्रह्मणः शरीरत्वं न सिद्ध्यति। चैत्रप्राणाः तद्वदा चैत्रेण धार्यन्ते। प्राणायाम क्रियादु च नियम्यन्ते। प्राणायाम प्रयुक्त व्याधि निवृत्त्यादि फलभाजस् तस्य शेषाश्च भवन्ति। तो एवमेव प्राणानां धारकत्वं यदि शरीरित्वं तो तत्र प्राणानाम् एव शरीरित्वं स्यात्। प्राणाः चैत्रप्राणा चैत्रेणैव धार्यन्ते। प्राणायाम क्रियासु च नियम्यन्ते। प्राणान् पूरगरे च कुम्भकादिविधौ प्राणायाम प्रयुक्ता व्याधिनिवृत्त्यादि फलभाजः तस्य शेषश्च भवति। तस्य शेषः फलरूपं किं प्राणायामेन व्याधिनिवृत्तिः। प्राणायामः परं बलम्। ये भस्त्रिकादिभिः कासकामलादि बहुविधा रोगा प्राणेन नश्यन्ते, प्राणायामेन नश्यन्ति। न च एते तस्य शरीराणि इति व्यवह्रियन्ते। तो तत्र चैत्रस्य चैत्रः यः प्राणादि प्राण चैत्रः यः स्वकीयान् यः चैत्रः प्राणेभ्यः धारयति प्राणान् नियमयति, तो तेन प्राणस्य शरीरं चैत्रम् इति वक्तुं न शक्यते।
प्राणेन्द्रियाणि तत्तदभिमानदेवतानाम् अहमभिमानविषयतया शरीरभूतेषु अव्याप्तेश्च एते शरीराणि न प्राणेन्द्रियादिषु प्राण इन्द्रिय एतेषां अभिमानी देवतानाम् अभिमानविषयता येषां यदि प्राणाभिमानी देवता भवति प्राणः तत्र आख्यायिका उपनिषत्सु वर्तते प्राणस्य मुख्यत्वं यस्य निर्गते सति शरीरम् अतीव अमङ्गलं भवति तस्यैव मुख्यत्वं तस्यैव तत्र इन्द्रियादिषु निर्गतेषु सत्सु काणः अपि जीवति बहिरः अपि जीवति मूकः अपि जीवति एकान्ततः तस्य अमाङ्गल्यं न भवति किन्तु यदानीं प्राणाः आसन्नः निर्गम्यमाणाः प्राणाः तथा पडवीषात् शङ्कुम् उदुपाट्य यदा घोटकः अश्वः वा अपगच्छति एवमेव सर्वाणि इन्द्रियाणि तस्य पृष्ठतः गच्छन्ति और शरीरं च निष्प्राणः अमङ्गलं भवति। तो एवं प्राणस्य अभिमानी देवतानाम् अहमभिमानविषया तस्य प्राणाभिमानित एकः प्राणेषु अपि भवति अहङ्ग्रहोपासना प्राणेन्द्रियादिषु तत्तभिमानि देवतानाम् अहमभिमानविषयतया शरीरभूतेषु अव्याप्तेश्च तत्र शरीरभूतेषु तत्तत् अभिमानदेवतायाः यद्वा अहमभिमानविषयतया प्राणाभिमानिनः अहं प्राणः इति अभिमानं यस्य भवति प्राणो ब्रह्म खं ब्रह्म इत्यादि विधौ प्राणे अहङ्ग्रहोपासीनः अहङ्ग्रहोपासना उपासना निरतस्य शरीरभूतेषु तस्य व्याप्तिर्न भवति प्राणैकपरिमिता शरीरादीनि व्यावृत्य प्राणे तस्य अहंता भवति प्राणेन्द्रियादौ जिनेषु अपि प्राणात्मवादिनः जिना भवन्ति कथं प्राणात्मैक्यवादिनः जिनाः भवन्ति किन्तु जिनेषु देहपरिमितप्राणस्वीकारात् जिनवत् केचन विशिष्टाद्वैतवादिनः अपि प्राणशरीरपरिमित देहपरिमितप्राणं स्वीकुर्वन्ति तेषामपि न चेति तस्य शरीराणि व्यवह्रियन्ते प्राणेन्द्रियादिषु तत्त्वविषयतः शरीरभूते प्राणेन्द्रियादयो हि प्राकृतसर्गोत्पन्नाः प्राकृतप्रलयपर्यन्तावस्थायिनः प्राणाः पंचप्राणाः अस्य ब्रह्मणो व्यक्तमो व्यक्तात्मतो अहङ्कारात् पंचतन्मात्रे एवं वायोः तत्र भवति प्राणः वायोः जी तो शरीरांतः संचारी वायु प्राणाः एतेषां प्राकृतप्रलयपर्यन्तावस्थायित्वं भवति प्राणानाम् इन्द्रियाणां च न च तदधिदेवतानां प्रतिमन्वन्तरं नवनवानां मध्ये काचिदपि देवता यत् प्राणेन्द्रियादि अवस्थानं तेषां धारयति नियन्त्रीभूता च अस्ति तर्हि प्राणा वै ऋषयः एवं प्रोक्तम् तो ऋषयः अत्र री इति गत्यर्थकधातुः सदैव गतिशीलत्वात् एव प्राणाः ऋषयः इति प्रोक्ता अन्यथापि प्राणानां तत्र प्राणस्य न च तदधिदेवतानां प्रतिमन्वन्तरं नवनवानां मध्ये काचिदपि देवता यावत् प्राणेन्द्रियादि अवस्थानं तेषां धारयत्री नियन्त्री शेषीभूता वा अस्ति अतो नास्ति तल्लक्षणं येन काष्ठलोषादिकम् अपि शरीरत्वेन सद्ग्रह्येत अत्र बादिना पुरा आशङ्कितम् आसीत् यत् तर्हि तु काष्ठलोष्टादिकम् अपि ब्रह्मणः शरीरं स्यात् यदि चिदचित् प्रपञ्चशरीरित्वं ब्रह्मणः तर्हि काष्ठलोषादीनां लोष्टादिषु कथं व्यावर्तनं तस्मात् प्रपञ्चस्य ब्रह्मशरीरत्वायोगात् यस्य पृथिवी शरीरम् इत्यादि व्यपदेशस्य तन्नियमत्वमात्रेण औपचारिकत्वात् प्रपञ्चस्य ब्रह्मशरीरत्वेन द्वेषादि अनर्हतया शान्तसन्नुपासीत इति वाक्यार्थवर्णनं न संगच्छत इत्याशङ्क्य शरीरलक्षणप्रदर्शनेन उक्तवाक्यार्थोपपादकं वायुसहितं वायुवीयसंहितावचनम् उदाहरति तथा हीति तस्मात् प्रपञ्चस्य ब्रह्मशरीरत्वात्
ब्रह्मशरीरत्वं नास्ति। तो अत्र ब्रह्मशरीरत्वं यस्य पृथिवी शरीरः यः पृथिव्याम् अन्तः सञ्चरन् यः पृथिवीं वेद इत्यादि अन्तर्यामी ब्राह्मणस्य का गतिः स्यात्? तत्र उच्यते व्यपदेशस्य तन्नियम्यत्वमात्रेणैव मात्रेण औपचारिकत्वात् प्रपञ्चस्य ब्रह्मशरीरत्वम् अत्र मुख्यं न भवति, औपचारिकम्। राहुः शिर इत्यादिवत् राहु एव शिरः, तो तद्वत् औपचारिकत्वम् अत्र ब्रह्मणः औपचारिकत्वेन गौणरीत्या ब्रह्मणः शरीरत्वम् इति प्रोक्तम्। तो द्वेषादि अनर्हता, तो शान्त तज्जलानुपासीत तत्र शान्त इति पदस्य को अर्थः? द्वेषादि अनर्हतया, तत्र शमादि युक्तस्यैव ब्रह्मणः उपास्तौ अधिकारत्वात् एवमपि अस्य अर्थः ऊहितुं शक्यते। न हीति विग्रहमिति छान्दसो लिंग व्यत्ययः। अच्छा, विग्रहम् विग्रह छान्दसो लिंग व्यत्यय, छान्द ये विग्रहम् भवति, विग्रह विग्रह पुल्लिंग पुल्लिंग पुल्लिंगं भवति, किन्तु अत्र लिंग व्यत्ययः विग्रहणसि व्यत्ययो बहुलं छन्दसि इति कृत्वा विग्रहम् इति पदम् अत्र प्रयुक्तम्। जी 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 अनेन श्लोकेन सामान्यतः सर्वप्रपञ्चस्य परमेश्वरशरीरत्वं दर्शितम्। द्वितीयश्लोकेन विशिष्य चेतनः चेतनात्मकस्य तस्य शरीरत्वं दर्शितम्। तस्य द्वितीयार्धे रूपमेव न सन्देहः इत्युक्त्या प्रपञ्चस्य तत्शरीरत्वं मुख्यमेव न तु औपचारिकम् इति दर्शितम्। आगमे तु एवमेव दृश्यं शरीरं तत्र एवं विधाः स्वप्रकाशात्मना किं नाम विश्रान्तस्य चित् चमत्कृतिं प्राप्तस्य योगिनः सम्पूर्णं दृश्यजातं दृश्यं नाम 37 तत्त्वात्मकं विश्वं तस्य शरीरं भवति। द्वितीयश्लोकेन विशिष्य चेतना चेतनात्मकस्य तस्य शरीरत्वं दर्शितं। तस्य द्वितीयार्धे रूपमेव न सन्देहः इत्युक्त्या प्रपञ्चस्य तत्शरीरत्वं मुख्यमेव न तु औपचारिकम् इति दर्शितम्। प्रपञ्चस्य तत्शरीरत्वं तत्शरीर ब्रह्मणः शरीरत्वं मुख्यमेव न तु औपचारिकं, तदुपपादनार्थं शरीरलक्षणसूचनपूर्वकं प्रपञ्चे तदनुगति विश्वं तस्य वशे यत् इत्युक्त्या दर्शिता। अनेन वश्यत्वरूपं, वश्यत्वं नाम नियम्यत्वम् एव। यः यस्य वशे भवति स तेन नियम्यते, यः यस्य वशे भवति स तु नियम्यते। तो वश्यत्वरूपं नियम्यत्वं शरीरलक्षणम् इति सूचितम्। स्वामी नियम्य भृत्यादिषु अतिव्याप्ति वारणार्थम, तत्र पुरा स्वामी नियम्य भृत्यादि भृत और दानादि गृहीतस्य एव तत् नियम्यत्वं यद्वा एतेषामेव नियमत्वं तत्र उदाहरणत्वेन पुरा दत्तं। तत्र अतिव्याप्ति वारणार्थं यो यद्व्यापनेन यस्तस्य स्वनियम्य प्रपञ्चव्यापकत्वम् उक्तं तदभिप्रायेणैव अत्र नामाष्टकनिर्वचनप्रकरणे अपि उक्तं। ये नामाष्टकनिर्वचनप्रकरणं भवति ये अष्टमूर्त्यधिकरणम्। सत्ये साधो च सशब्द सद्विरेव प्रयुज्यते, विपरीते त्वसदशब्द कथ्यते वेदवादिभिः सदा ये वायव्य संहितायां मन्ये ये न जाने कुतस्मात् विश्वगुरोर्विभोः रूपमस्य न संदेहो विश्वं तस्य वशे यतः सच्च जगद्विश्वं शरीरं परवेष्ठिनः वृक्षस्य मूलसेकेन शाखा पुष्यन्ति वै यथा शिवस्य पूजया तद्वद पुष्यत् यस्य वपुर्जगत्। शिवपूजनेन शिवस्य यत् शरीरं जगत् तस्य पोषणं भवति, तत् तुष्यति।
आत्मा तस्य अष्टमी मूर्ति शिवस्य परमात्मनः शिवस्य अष्टमी मूर्ति यजमान मूर्ति ईशान मूर्ति आत्मा इति नामधेयः व्यापिते तरमूर्तीनां विश्वं तस्मात् शिवात्मकम् देहिनो यस्य कस्यापि निग्रहः क्रियते यदि अनिष्टम् अष्टमूर्तिस्तथा ये तत्र तद्दिनम् अस्माभिः विचारितं तो ब्रह्मणः नान्यत् किञ्चन विद्यते विमृशतां यस्मात् परस्मात् विभो तो यस्मात् विभो परस्मात् अन्यत् किमपि न विद्यते अर्थात यः कश्चिदपि अस्मिन् अष्टमूर्त्यात्मके प्रपञ्चे यः कश्चिदपि यदि अवहेल्यते यस्य कस्यापि यदि प्रताडनादिकं क्रियते तेन शिव एव ताडितः स्यात् शिवस्यैव तत् अपचारः भवति शिवतत्त्वा आदिभूम्यन्तं पृथिव्यादिपटादितु व्याप्य अधिष्ठति शिवः तस्मात् विष्णुः अत्र शिव एव विष्णुः तत्कथं शिवतत्त्वम् आरभ्य और पृथ्वी तत्व पर्यंतेषु षट्त्रिंशत् तत्वेषु घटादि च पृथिव्यादि घटादि च व्याप्य अधितिष्ठति तान् धारयति विभरति अत एव व्यापनात् धारणात् च विष्णुः शिवः विष्णुः उदाहृतः स्वामी भृत्या संस्पृष्टस्तं नियच्छति नाविको नावमारुह्य नियच्छन्नपि तदेकदेशे वर्तते कृत्रिमव्याघ्रः अच्छा देहिनो यस्य कस्यापि निग्रहः क्रियते यदि अनिष्टमष्टमूर्तेः तन्नात्र कार्या विचारणः सर्वोपकारकरणं ग्रहणं यथा अस्य जातः विचिः स्वामी भृत्या असंस्पृष्टस्तं नियच्छति नाविको तं नियच्छति भृत्य असंस्पृष्टस्तं नियच्छति तत्र भृतकं वेतनं प्रातिस्विकादिकं दत्त्वा दानादिकं दत्त्वा स्वामी भृत्यं निर्दिष्टभृतकं प्रतिवार्ता प्रतिवस्तुः तत्र गलचन्द्रिकया यद्वा गोशिङ्गकया कार्ये न नियोजयति तो असंस्पृष्टः तं घृतकं नियच्छति नाविको नावमारुह्य नियच्छन्नपि तदेकदेशे वर्तते यथा नाविकः नौकाम् आरुह्य तो नौकायाः एकदेशे यत्र ये किं भवति कर्णम् इति चप्पु इति देशभाषायां तं चालयति एकस्मिन् कोणे उपविश्य तो सम्पूर्णां नौकां चालयति अर्थात् तत्र व्याप्तिः पक्षः तत्र न भवति कृत्रिमः व्याघ्रः पुमान् व्याघ्राकृतिः दारुचर्मादि यन्त्रम् अनुप्रविश्य नियच्छन्नपि न तद्व्याप्य अधितिष्ठति तो प्रविश्य नियच्छन्नपि तो कृत्रिमव्याघ्रः ये अन्येषु ये पशून् खादन्ति हरिणादीनि ये शस्यं खादन्ति तेषाम् उच्चाटनाय कृत्रिमव्याघ्रः तत्र नियुज्य जनैः कृषिबलैः तत्र नियुज्यते क्षेत्रादौ स्वव्याघ्राकृतिः दारुचर्मादियन्त्रम् अनुप्रविश्य नियच्छन्नपि न तद्व्याप्य अधिष्ठति तेन तस्मिन् व्याघ्रस्य व्याप्तिः तद् न भवति हस्तपादादिकं युक्तावस्थापन्नं कदाचित् प्रेरणादि अनाधितिष्ठन्नपि व्याप्य नाधितिष्ठति इति न तेन तेषु अतिव्याप्ति अत्र अतिव्याप्तिः दोषः उदाहरणे तो अतिव्याप्तिः न भवति उदाहरणे अतिव्याप्तिदोषः भवति किं न अतिव्याप्तिः स्वातन्त्र्येण भवति व्यभिचारः उदाहरणे वैषम्यं भवति उदाहरणे अतिव्याप्तिदोषः न भवति नाधितिष्ठति न तेषु अतिव्याप्तिः परस्परसंयोगविशेषरूपत्वात् रूपावस्थाविशेषापन्नं तु हस्तपादादिकं शरीरम् एव इति तस्य लक्षणत्वात् तत्र नातिव्याप्तिः प्राणेन्द्रियवर्गस्यापि लिङ्गशरीरान्तर्गतत्वेन लक्ष्यत्वात् तत्रापि नातिव्याप्तिः अत्र अतिव्याप्तिदोषः यथा शङ्कितं वादिना तत्सर्वम् एकैकं कृत्वा निराक्रियते संसारेणः चित्तशक्तिव्याप्त्यां स्वशरीरेणीयं यप्रदेश अनधिष्ठाय एव नियच्छन्ति
मुक्ताः चित्शक्तिव्याप्त्या एव विश्वम् अधिष्ठाय नियच्छन्ति इति न क्वापि अव्याप्तिः अतिव्याप्तिं निरस्य व्याप्तिं निरसति इदं च जगज्जनमादिक ब्रह्मलक्षणवत् कदाचित् कम् उपलक्षणतया लक्षणं न विशेषणतया तत्र अपराशंका इदं तु अतिव्याप्ति व्याप्ति इत्यादि जगज्जनमादि लक्षणवत् कदाचित् कम् उपलक्षणतया लक्षणं ये जगज्जनमादि हेतुत्वं यस्मात् किं वर्तते यतो वा इमान् भूतानि जायन्ति येन जातानि जीवन्ति यत्प्रयन्ति अभिसंविशन्ति तत्सर्वं अस्मिन् कदाचित् तत्त्वं भवति स्वरूपलक्षणया सदादिविशिष्टः ब्रह्म सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि रीत्या ब्रह्म स्वमहिमनि एव अवस्थितः किन्तु जगत् प्रपञ्च व्यपेक्षया प्रपञ्चस्य जगज्जन्मादि हेतुत्वव्यपेक्षया ब्रह्मणा यन्निरूपणं तत् कादाचित् तस्मिन् कादाचित् कत्वं भवति कादाचित् कम् उपलक्षणतया लक्षणं न विशेषणतया तत्र विशेषणं तु स्वरूपलक्षण एव अतः सुषुप्त शरीरस्य शरीरत्वापत्तिः इति दोषस्य नावकाशः पुरा यत्प्रोक्तं सुषुप्तशरीरस्य मूर्छमुक्तं मूर्छितस्य वा तत्र धारणम् अपि तत्र न भवति नियम्यत्वम् अपि न भवति तो तत्र किं शरीरत्वं न भवति जीवस्य भवति एव एवं तत्र शरीरत्वापत्तिदोषस्य अवकाशः नास्ति नैवं स न च एवं सति मुक्तौ यावदधिष्ठास्यति चेत् चैत्रः तावत् तं प्रति संसारावस्थायामपि शरीरत्वापत्तिर्दोषः यावत् अधिष्ठास्यति चैतः अत्र चैत्रम् एवं सति मुक्तौ मुक्तदशायां यावत् चैत्रः अधिष्ठास्यति चैत्रशरीरेण शरीरपातं यावत् चैत्रस्य स्थितिः भवति तं प्रति संसारावस्थायामपि शरीरत्वापत्तिः दोषः आयाति नो चेत् तस्य शरीरस्य स्थितिः मुक्तः वा बद्धः वा यथावदेव प्रतीयते यथावत् दृश्यते तो तेन इष्टापत्तिः अतः एव मनुष्यादि शरीर मात्र विषय परिच्छिन्न अहंभावस्य भ्रांतिरूपत्वं भाष्ये तत्र तत्र आविष्कृतम् भाष्ये नाम अस्मिन् श्रीकण्ठ भाष्ये इदमेव शरीरलक्षणं सूचयितुं यः पृथिव्यां तिष्ठन् इत्यादि अंतर्यामी ब्राह्मणे परमेश्वरस्य पृथिव्यादिषु बहिरन्तश्च व्याप्तिदर्शनपूर्वकं पृथिव्यादेः तन्नियम्यत्वम् उक्तम् एवं परमेश्वरस्य सर्वप्रपञ्चशरीरकत्वे लक्षणमुखेन सिद्धे साधुषु इव असाधुषु अपकारिषु अपि परमेश्वर शरीरत्व भावना द्वेष निग्रह बुद्ध्यादि त्यागो योगिनी कार्या इति सत्ये सार्धा च इति गाथारूपेण श्लोकेन दर्शितम् शांत तज्जलानि तुपासीत इत्यस्मिन् शांत इत्यस्य को अर्थः शांत नाम एवं उपासीत आगे नारायण समीचीनम् नहीं इदानीं तु अत्रैव अस्मि किञ्चित् दिनानन्तरं तत्र आगमिष्यामि अच्छा अच्छा चलिए महाराज मैं आऊंगा आपका दर्शन के लिए नवरात्र के बाद अच्छा नारायण अभी तो ठीक है एवं प्रपंच परमेश्वरयोः शरीर शरीरी भावे सति तथा परमेश्वरः पूजया तुष्यति एवं प्रपंचानुग्रहेण परमेश्वरस्तुष्यति इति सूचयितुं वृक्षस्य मूलसेचन इति दृष्टान्तः दत्तम् सर्वव्यापकः भगवान् भाष्यकारः ब्रह्मसूत्रभाष्ये आद्यशङ्कराचार्यवर्याः लिखन्ति यत् सर्वव्यापकोऽपि भगवान् विष्णुः यथा शालग्रामशिलायाम् अर्चितः प्रसीदति एवमेव सर्वव्यापकः सन्नपि सार्वात्म्येन चदचित् प्रपंच शरीरी परमेश्वरः यदि पृथक् लिंग विग्रहादो वर्षितः गुरु विग्रहे लिंगे अन्यत्र वा शिवः अर्चितः तेन संपूर्णं तस्य संपूर्णं ब्रह्मांड जातं तेन अर्चितं भवति
एकस्मिन् देशेऽपि अर्जिताः सन् तत्र मूलनिषेचनन्यायेन मूलसेकेन यथा वृक्षस्य मूलसेचनेन सम्पूर्णं वृक्षः सिक्तं भवति, एवमेव परमेश्वरस्य उपासनया सम्पूर्णं विश्वप्रपञ्चं यच्च परमेश्वरस्य शरीरकल्पं शरीरं तस्य निषेचनं भवति, तृप्तिर्भवति। अन्यत्र आगमेषु लिखितं स्वइष्टमानलिङ्गेन विश्वं सन्दर्पितं भवेत्। यथा लिङ्गविग्रहादौ अस्माभिः शिवः तत्र आराध्यते, शिवाभिषेकादिभिः षोडशोपचारैः शिवस्य अर्चना क्रियते, किन्तु तत्र शिवस्य एव सर्वव्यापकस्य शिवस्य तस्य अवस्थितेः तस्य च शिवस्य विश्वरूपत्वात् विश्वस्य तस्यैव शिवस्य शरीरत्वात् तत्र अर्चितः अभिषेचनेन विश्वं सन्दर्पितं, स्वइष्टमानलिङ्गेन विश्वं सन्दर्पितं भवेत्। तो तत्र मूलनिषेचन न्यायेन मूलसेकेन इति श्लोकेन दृष्टान्तः उपन्यस्तः। लिङ्गपुराणादिषु परमेश्वरमूर्त्यष्टकपरिगणनप्रकरणे भूमि अम्भोऽग्निमरुद्व्योम भास्करा दीक्षिता शशि अत्र वर्ण पाठक्रमात् अर्थक्रमावलीयान् भवति इति न्यायेन तत्र भूरम्भान् शनलो निलोम्बर महरनाथो हिमांशुः पुमान् इति युक्ते सति पुमान् इति वचनेन जीवः ईश्वरः यजमानः वा गृह्यते। तो यज्वनां परिगणनात् तद्व्यतिरिक्तचेतनानां परमेश्वरशरीरत्वं नास्ति। यजुवस्वेव परमेश्वरशरीरत्वभावनया द्वेषनिग्रहादिबुद्धिः त्यक्तव्या। अत्र ना देवो देवमर्चयेत् ना रुद्रः रुद्रमर्चयेत् इत्यादि वचनेभ्यः देवो भूत्वा यद्देवम् इति वचने इति वचोभिः परमेश्वरस्य एव तत्र सर्वशरीरत्वं केवलम् अर्चकस्य अर्चेवा परमेश्वरबुद्धिः निधेया न तु अन्यत्र तद्व्यतिरिक्तेषु इति रागद्वेषप्रसङ्गः मा भूत् इति तद्व्यावर्धनाय परमेश्वरशरीरत्वभावनया द्वेषनिग्रहादि महाबुद्धिः त्यक्तव्या। तत्र न यथा शरीरे यथा परमेश्वरे तथैव यजमाने और तथैव संपूर्णे विश्वजाते परमेश्वरस्य व्याप्तिम् अनुसन्दधतः एव अभिषेकः विश्वस्य तृप्तये भवति, तेन सर्वगतः परमेश्वरः प्रीणाति। शङ्कावारणार्थं ममात्मा आत्मा तस्य अष्टमी मूर्तिः यजमानमूर्ति तथा भीमेशानौ इति यदविधान ईशानमूर्तिः आत्ममूर्तिः और ब्राह्मणारण्यक ग्रंथेषु यजमानमूर्तिः इति दीक्षितः ब्राह्मणः भवति यजमानमूर्तिः ईशानमूर्तिः। तो क्वचित् तस्यापि तत्सतु स्वात्मा भेदेन ईश्वरम् अभ्युपगच्छति, अतएव यद्वा स्वात्मा भेदेन परमेश्वरं भावयन् पूजादौ प्रवृत्तः भवति, अतएव तस्य आत्मा अष्टमी मूर्तिः। सर्वचेतनानां तत्शरीरत्वं विशिष्य दर्शितम् अनेनैव श्लोकेन मूर्त्यष्टकमध्ये विशिष्य भूतानां परिगणनात् अन्येषाम् अचेतनानां तत्शरीरत्वं नास्ति शङ्कापि विश्वं तस्मात् शिवात्मकम् इत्युक्त्या निराकृतः। तो केवलं चैतन्यं वेदान्तिषु इव तत्र जडस्य पृथक् सत्ता न भवति। जडस्य प्रमातृ अज्ञातज्ञत्वाभावः किं जडस्यापि सिद्धिः परमात्मा चैतन्येन भवति। तो चैतन्यस्यैव सत्ता स्यात्, जडस्य सत्ता न भवति। अतएव मैवं वक्तव्यं यत् जडाजड प्रपञ्चविशिष्टः विशिष्टं विश्वं परमेश्वरस्य शरीरं ब्रह्मणः शरीरं केवलं चैतन्यमेव ब्रह्मणः शरीरम् इति वक्तव्यम्। अन्यत्र चिदात्मैक्य प्रतिपत्तिदारण्यं जीवनमुक्ति चिदात्मैक्य प्रतिपत्तिदारण्यं जडत्वव्यावर्तनाय भवति। ये शैव त्रिक आगमेषु चिदात्मैक्य प्रतिपत्तिदारण्यं जीवनमुक्ति अस्य को अर्थः चैत्यमानेषु देहादिषु अपि चिदात्मैक्य प्रतिपत्तिदारण्यं जीवनमुक्तिः। तो चैत्यमानः देहादीनां जडत्वे न कापि बाधा। अहं देहं जानामि, मम देहमां न जानाति। देह जडत्वं विसंज्ञः तत्र दृश्यत्वात् परिचिन्नत्वात् घटादिवत् एवम् ऊहा शैवागमिकैः अपि क्वचित् क्रियते। तो तत्र
चैत्येषु चैत्यमानेषु देहादिषु चिदात्मैक्यप्रतिपत्तिदार्ढ्यं तत्र चिदात्मना अधिष्ठितत्वात् चिदात्मना एव चैतन्येन जडस्य सिद्धिर्भवति न तु जडेन चैतन्यस्य सिद्धिः अत एव पृथक् जडस्य पृथक् सत्तायाः का किं प्रयोजनम् अत एव तस्य पृथक् सत्ता न क्रियते इति चेत् न जडेऽपि अत एव शैवागकानां मते लोष्टपाषाणादौ यद् पार्थिवेश्वरादौ शिवार्चनं क्रियते यद् लिङ्गविग्रहादौ शिवस्य पूजनं क्रियते तत्सर्वं समर्थ्यते अतिव्याप्तिदोष तत्र व्यापकत्वात् अष्टमूर्तिप्रकरणे किं वर्तते पूरं भांसनलो नीलोऽम्बरमहरनाथो हिमांशोः पुमान् इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् नान्यत किंचन विद्यते विवृषतां यस्मात् परस्माद् विभोः तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये अद्य विलम्बः जातः एतावता विरमिष्यामः ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्मा परमार्थावभासिने जी स्वामी जी। तो भवता श्वः समयेन अत्र प्राप्तव्यम् जी स्वामी जी, कति वादने प्राप्तव्यं तत्र? ये पूर्वाह्न एव आगम्यताम् जी तथा आहनिकं सन्ध्यावन्दनादिकं समाप्य अत्र आगम्यताम् जी स्वामी जी। अच्छा नारायण Realmente, Fanny.